श्रद्धा सूक्तम्। श्रद्धयाग्निरिते पंचर्चस्य सूक्तस्य कामायनी श्रद्धा ऋषिः श्रद्धा देवता अनुष्टुप् छन्दः पाठे विनियोगः। श्री गुरुभ्यो नमः। हरिः ओम्। श्रद्धयाग्ने समिध्यते श्रद्धया हूयते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि प्रियं श्रद्धेदतः प्रियं श्रद्धेदिदासतः प्रियं भोजेषु यज्ञस्येदं म उदितं कृधे यथा देवा असुरेषु श्रद्धा मुग्रेषु चक्रिरे एवं भोजेषु यज्ञस्वस्माकमुदितं कृधे श्रद्धां देवा यजमाना वायो गोपा उपासते श्रद्धां हृदाध्यया कोत्या श्रद्धया विन्दते वसु श्रद्धां प्रातर्हवामहे श्रद्धां मध्यं दीनं परे श्रद्धां सूर्यस्य निमृचे श्रद्धे श्रद्धापयेह नः।